श्रीगुरुभ्यो नमः। पृथिव्यधिकाररूपशब्दान्तरेभ्यः ता आप ऐक्षन्त बह्व्यस्याम प्रजाये महीति ता अन्नमसृजन्त इति श्रूयते। तत्र संशयः किम् अनेन अन्नशब्देन व्रीहियवादि अभ्यवहार्यं वा ओदनादि उच्यते किं वा पृथिवी इति। अत्र वस्तुगत्या पृथिवी एव उच्यते। पृथिव्याः उत्पत्तिः अत्र विवक्षिता इति निर्णयं कर्तुम् इदम् अधिकरणम् आरभ्यते। तत्र अन्नशब्दश्रुतः इति कृत्वा संशयः। अन्नशब्दस्य लोके पृथिव्यां शक्तिर्नास्ति, प्रसिद्धिर्नास्ति। तर्हि अन्नशब्देन किमुच्यते इत्युक्ते लोके वस्तुगत्या ओदनादिकम् अन्नशब्देन उच्यते। अथवा व्रीहियवादि कथञ्चित् ओदनस्य उपादानभूतं व्रीहियवादिकम् अन्नशब्देन उच्यते। तयोर्मध्ये यत्किञ्चित् विवक्षितं न तु पृथिवी इति पूर्वपक्षः कर्तव्यः। तत्र इदानीं भाष्यं पठामः। तत्र प्राप्तं तावत् व्रीहियवादि ओदनादि वा परिगृहीतव्यमिति। व्रीहियवादिकं वा ओदनादिकं वा परिगृहीतव्यं। तत्र हि अन्नशब्दः प्रसिद्धो लोके। अस्तु, इदानीं लोके तथा प्रसिद्धं भवतु, अथापि इदं भूतानाम् उत्पत्तिप्रकरणं। तत्र प्रकरणानुसारेण खलु अर्थः ग्राह्यः इति शङ्कायां तत्र समाधानमुच्यते पूर्वपक्षिणा। वाक्यशेषविरोधात् प्रकरणम् उल्लङ्घ्यापि अस्माभिः अर्थो गृहीतव्यो भवति इति। कः वाक्यशेषः इति चेत् उच्यते वाक्यशेषोऽप्येतम् अर्थम् उपोद्बलयति। अस्यैव वाक्यस्य शेषः। तस्मात् यत्र क्वच वर्षति तदेव भूयिष्ठमन्नं भवति इति। तस्माद् यत्र क्वच वर्षति तदेव भूयिष्ठमन्नं भवति इत्यस्ति। अत्र किं भवति, व्रीहियवाद्येव हि सति वर्षणे बहु भवति न पृथिवी इति। यत्र क्वच वर्षति, वर्षणे जाते वृष्टौ जातायां बाहुल्येन भवति इति वाक्यस्य अर्थः, वाक्यशेषस्य अर्थः। तर्हि वर्षणे जाते भूयिष्ठत्वं कस्य? व्रीहियवादीनामेव। साक्षात् ओदनादीनामपि न भवति, व्रीहियवादीनामेव तद्युज्यते इति कृत्वा व्रीहियवाद्येव सति वर्षणे बहु भवति न पृथिवी बहु भवति इति वक्तुं न शक्यते। पृथिव्याः भूयिष्ठत्वं, पृथिवीभूतस्य भूयिष्ठत्वम् इति अवश्यं वक्तुं न शक्यते। अतः व्रीहियवादिकमेव ग्राह्यम् इति पूर्वपक्षः। एवं प्राप्ते ब्रूमः पृथिव्येव इयम् अन्नशब्देन अद्भ्यो जायमाना विवक्ष्यते। पृथिव्येव इयम्। अत्र वस्तुगत्या छान्दोग्ये षष्ठप्रपाठके विद्यमानं वाक्यमादाय अत्र विचारो न। पश्यन्तु, तत्र श्रुतिसङ्ख्यां पश्यतु। षष्ठाध्याये वर्तते खलु, सत्यं। परन्तु षष्ठाध्याये एव अन्यदपि वाक्यमस्ति, तदादाय प्रश्नो न। अद्भ्यपृथिवी इति तैत्तिरीये वर्तते, तदादाय विचारो न। मया अन्यथा उक्तं, तैत्तिरीये विद्यमानं वाक्यमादाय विचारो न। तत्र तु स्पष्टता एव अस्ति। तैत्तिरीये तु अद्भ्यपृथिवी इति स्पष्टं वर्तते। छान्दोग्ये दृष्ट्वा एव संशयः। एवं भ्रान्त्या उक्तं, छान्दोग्ये विद्यमानं दृष्ट्वा संशयः। तैत्तिरीये विद्यमानं वाक्यं पश्यामश्चेत् संशयो न भवति, यतः तत्र अद्भ्यपृथिवी इति स्पष्टं वर्तते। तत्र एतादृशवाक्यशेषोऽपि नास्ति। छान्दोग्ये एव एतादृशं वाक्यं दृश्यते। तत्र तेजोबन्नानि इत्येव व्यवहारश्च। अन्नशब्देन पृथिवी उच्यते इति वक्तव्यं, परन्तु तत्र वाक्यशेषस्तु तत्र अनुकूलो नास्ति इति मत्वा पूर्वपक्षी एवम् आपादयति इत्येव। एवं प्राप्ते ब्रूमः पृथिवी एव इयम्। अत्र सूत्रे पृथिव्यधिकाररूपशब्दान्तरेभ्यः इत्यस्ति सूत्रम्। एकं पदं न,
पृथिव्यधिकारः इति न, पृथिवी इति पृथक् पदं, पृथिवी इति साध्यं निर्दिश्यते अधिकाररूपशब्दान्तरेभ्यः इति, अधिकारात् रूपात् शब्दान्तरात् प्रत्येकं हेतुः। तदेव भाष्यकारः लिखति पृथिव्येव इयम् अन्नशब्देन अद्भ्यो जायमाना विवक्ष्यते इति। कस्मात्? अधिकारात् रूपात् शब्दान्तराच्च। अधिकारस्तावत् तत्तेजोसृजत तदपोसृजत इति महाभूतविषयो वर्तते। प्रथमतः अधिकारस्तु महाभूतानां सृष्टिनिरूपणार्थम् आगतः अयम् अधिकारः। अधिकारः प्रकरणं, महाभूतसृष्टिप्रकरणमिदं व्रीहि यवादिकं तु भौतिकं, तस्मात् तस्य ग्रहणं न न्याय्यम्। एकं तत्र क्रमप्राप्तां पृथिवीं महाभूतं विलङ्घ्य न अकस्मात् व्रीह्यादि परिग्रहो न्याय्यः इति। तथा रूपमपि वाक्यशेषे पृथिव्यनुगुणं दृश्यते। रूपम् इत्यनेन वर्ण एव विवक्षितः। रूपं यत् कृष्णं तदन्नस्य इति, यत् कृष्णं तदन्नस्य इत्युक्तम्। अत्र इदानीम् अन्नशब्देन किं ग्रहीतव्यं भवति इति पश्यन्तु। न हि ओदनादेः अभ्यवहार्यस्य कृष्णत्वनियमोऽस्ति। ओदनादेः अभ्यवहार्यस्य, अभ्यवहारो नाम भक्षणं, भक्ष्यमाणस्य ओदनादेः कृष्णत्वनियमः नास्ति। नापि व्रीह्यवानां तेषामपि कृष्णवर्णः इति तु नास्ति। तर्हि अत्र कृष्णवर्णः कस्य युज्यते इत्युक्ते पृथिव्याः एव युज्यते इति कृत्वा अपि यत् कृष्णं तदन्नस्य इत्यत्र निर्दिश्यमानरूपबलादपि अन्नशब्देन पृथिवी विवक्षिता इति निर्णयितुं शक्यते इति अभिप्रायः। तदानीं शङ्का, ननु पृथिव्याः अपि नैव कृष्णत्वनियमोऽस्ति। पयः पाण्डुरस्य अङ्गाररोहितस्य च क्षेत्रस्य दर्शनात्। पयः क्षेत्रं, पृथिवी इत्युक्ते तत्र अन्यादशवर्णेन दृश्यते। क्षेत्रं खलु वक्तव्यं, व्रीह्यवादिकं न, क्षेत्रं पृथिवी क्षेत्रमेव वक्तव्यं। तद् यदा सस्यं विना यदा दृश्यते तदानीं पयः पाण्डुरं भवति, अङ्गाररोहितं वा भवति क्षेत्रम् इत्येव दृश्यते लोके। तर्हि तस्यापि कृष्णत्वनियमो नास्ति खलु इत्युक्ते नायं दोषः बाहुल्यापेक्षत्वात् इति। बाहुल्येन कृष्णवर्णः इति तदादाय अत्र उक्तं। भूयिष्ठं हि पृथिव्यां कृष्णं रूपं न तथा श्वेतरोहिते। इदमपि उक्तं तावदेव, तथा तृप्तिकरम् इति वक्तुं न शक्यते। पृथिव्याः बाहुल्येन कृष्णरूपमस्ति इत्युक्ते अस्तु कथञ्चित् स्यात् तावदेव, तथा दृढं नास्ति। परन्तु पौराणिकाः समामनन्ति इति तु अग्रे। पौराणिकाः अपि पृथिवीच्छायां शर्वरीम् उपदिशन्ति, सा च कृष्णाभासा इत्यतः कृष्णं रूपं पृथिव्याः इति श्लिष्यते। पौराणिकाः अपि पृथिवीच्छायां शर्वरीम् उपदिशन्ति। शर्वरी रात्रिः पृथिवीच्छाया इति एवं पौराणिकाः कल्पयन्ति। इदं सत्यं वा न वा इति अस्माकं नापेक्षते, परन्तु इदं कल्पनमपि कदा सङ्गच्छते इत्युक्ते पृथिवी सादृश्ये सत्येव सङ्गच्छते। तर्हि शर्वर्याः वर्णः कृष्णवर्णः इति ज्ञायते। तदनुसारेण पृथिव्याः अपि कृष्णं रूपम् इति अभिप्रेतं वर्तते इति युज्यते तावदेव। एवञ्च एतत् सर्वम् औचित्यमात्रेण हेतुः, तथा मुख्यो हेतुः एतावन्मात्रेण निर्णयो भवति इति वक्तुं न शक्यते। परन्तु इदमपि अस्ति। तेन अन्ततो गत्वा अधिकारस्तु मुख्यः हेतुः। भूतानाम् अधिकारो वर्तते, वाक्यशेषस्तु अन्यथा नेतुं शक्यः। एवञ्च अन्यथा नेतुं शक्यस्य वाक्यशेषस्य कृते अयम् अधिकारः त्यक्तव्यः इति नास्ति। भूतानाम् उत्पत्तेः प्रकरणमिदं, तस्मिन् प्रकरणे अन्यथा नेतुं शक्यः कश्चन वाक्यशेषो दृष्टः इति एतावन्मात्रेण अन्नशब्देन व्रीह्येवादिकमेव विवक्षितम् इति तु न वक्तव्यम् इति। श्रुत्यन्तरमपि समानाधिकारम्
अद्भ्यपृथिवी इति भवति। अयमपि मुख्यो हेतुः अधिकाररूपशब्दान्तरेभ्यः तैत्तिरीये बृहदारण्यकेपि अद्भ्यपृथिवी इति भवति। बृहदारण्यके किमस्ति? तद्यदपां शर आसीत् तत् समहन्यत सा पृथिवी अभवत् इति। अपां शर आसीत् तत् समहन्यत, अपां समूहः आसीत् तदेवं संहताः सत्यः पृथिवी अभवत् इति। अपां समूहः अपां घनीभावेन पृथिवी उत्पन्ना इत्येवं कथनं वर्तते। इदं भूतविषयं, भौतिकविषयं न। तस्मात् तत्रापि पृथिवी इत्येव शब्दप्रयोगः अस्ति। तैत्तिरीयेपि अद्भ्यपृथिवी इत्येव अस्ति। तत्र समानस्थाने छान्दोग्ये यदा पठ्यते तदानीं भूतानां मध्ये पृथिव्याः एव इयम् उत्पत्तिः उच्यते इति। पृथिव्यास्तु व्रीह्यादेरुत्पत्तिं दर्शयति। पृथिव्याः ओषधयः ओषधीभ्यो अन्नम् इति च तैत्तिरीये। एवम् अधिकारादिषु पृथिव्याः प्रतिपादकेषु सत्सु कुतो व्रीह्यादिप्रतिपत्तिः। तस्मात् व्रीह्यवादीनाम् अत्र ग्रहणं न न्याय्यं। प्रसिद्धिरपि अधिकारादिभिरेव बाध्यते इति। प्रसिद्धिः लोके अन्नशब्देन रूढ्या अन्यस्य भक्षणीयस्य अन्नस्य व्रीह्यवादेश्च प्रसिद्धिरस्ति इति उक्तम्। अस्तु, लोके तथा अस्तु, तथापि अत्र तस्य ग्रहणं न न्याय्यम् इति तु प्रकरणविरोधादेव तत् बाध्यते। वाक्यशेषु अपि पार्थिवत्वात् अन्नाद्यस्य तद्वारेण पृथिव्याः एव अद्भ्यप्रभवत्वं सूचयति इति द्रष्टव्यं। वाक्यशेषोऽपि अन्यथा नेतुं शक्यः इति। यथा श्रुतिः अन्यथा नेतुं शक्या इत्युक्तम्। अन्नम् इति श्रुतिः, अन्नम् इति रूढशब्दः कुत्र व्रीह्यवादिषु वा अद्यमाने अन्ने वा। वस्तुगत्या किं वक्तव्यम्? अद्यमाने अन्ने एव तस्य रूढिः। व्रीह्यवादिष्वपि कथञ्चित् प्रयोगः इत्येव वक्तव्यं। वाक्यशेषस्तु कस्य युज्यते? व्रीह्यवादेर्युज्यते, न तु भक्ष्यमाणस्य अन्नस्य। भक्ष्यमाणस्य अन्नस्य अनुकूलो नास्ति, व्रीह्यवादेरेव अनुकूलः वाक्यशेषः इत्येव वक्तव्यं। व्रीह्यवादौ तथा रूढिरस्ति वा इत्युक्ते संशये एव। अन्नम् इत्यनेन अस्तु गौण्या प्रयोगः इत्यपि वक्तुं शक्यते, तथा रूढिर्नास्ति इत्येव अस्माभिर्वक्तव्यं। कथञ्चित् तत्रापि रूढिरस्ति इति केनचित् वादः क्रियते चेदपि केवलम् अनेनैव कारणेन तत्र प्रकरणवशात् श्रुतिः बाध्यते इति वक्तुं न शक्यते खलु इति उच्यते चेदपि, प्रकरणं दुर्बलप्रमाणम् इति उच्यते चेदपि तथा न। इदं प्रकरणम् अन्यथा नेतुं न शक्यं, श्रुतिस्तु अन्यथा नेतुं शक्यते इति सः पूर्वपक्षी खण्डयितुं शक्यते। अपि च अन्यत्र श्रुतिरेव अस्ति इति तैत्तिरीयादिवाक्यं प्रदर्श्य पूर्वपक्षी अवश्यं खण्डनीयो भविष्यति। एवं वाक्यशेषोऽपि अन्यथा नेतुं शक्यते इति तत् प्रदर्श्यते। वाक्यशेषु अपि पार्थिवत्वात् अन्नाद्यस्य तद्वारेण पृथिव्याः एव अद्भ्यप्रभवत्वं सूचयति इति द्रष्टव्यम्। यतः पार्थिवत्वं वर्तते अन्नादेः, अद्यमानस्य अन्नस्य अपि पार्थिवत्वं वर्तते इति कृत्वा तत् कारणं पृथिवी कारणं भवति, अथवा न पृथिव्याः कार्यं भवति इति कृत्वा कार्यद्वारेण कारणं निर्दिश्यते इति स्वीकर्तव्यम्। इत्युक्ते वर्षणप्रयुक्त बाहुल्यं व्रीह्यवादेरेव दृश्यते। तद्वारा तर्हि व्रीह्यवादीनां व्रीह्यवाद्यनुकूलेन वाक्यशेषेण तत् कारणीभूता पृथिवी सूच्यते इति वक्तव्यम्, अन्या गतिर्नास्ति। एवम् अन्यथा नेतुं शक्यते च वाक्यशेषः इति स्थिते तादृशवाक्यशेषमात्रेण अन्नशब्दः पृथिवीपरः इति न वक्तव्यं। तस्मात् पृथिवी इयम् अन्नशब्दा इति, अन्नशब्देन उच्यमाना इयं पृथिवी एव इति निर्णयः। अग्रिमम् अधिकरणम्
तदभिध्यानादेव तु तल्लिङ्गात् सः। एतावता भूतानां पञ्चानामपि उत्पत्तिः समर्थिता। इतः परं किम् इमानि वेदादीनि भूतानि स्वयमेव स्वविकारान् सृजन्ति आहोस्वित् परमेश्वर एव तेन तेन आत्मना अवतिष्ठमानः अभिध्यायन् तं तं विकारं सृजति इति सन्देहे सति। सन्देहो जायते इति। कः सन्देहः? अत्र उपादानत्वं कस्य इति उक्तम्। उपादानत्वं नाम आकाशाद् वायुः, वायोरग्निः, अग्नेरापः इत्यादि स्थले पञ्चमी बलात् वायुं प्रति आकाशस्य उपादानत्वमस्ति। आकाशावच्छिन्नायाः सद्देवतायाः सत्पदार्थस्य परमात्मनश्च उपादानत्वमस्ति। एतत् सर्वं समर्थितं। परन्तु इदानीं कर्तृत्वं निमित्तं, कर्तृत्वेन निमित्तत्वं कस्य इति इदानीं विचारः। तत्र तर्हि वक्तव्यं परमेश्वरस्य कर्तृत्वम् इति समर्थनं कर्तव्यं। परन्तु तत्र पूर्वपक्षी वदति वेदादीनामेव स्वयमेव कर्तृत्वं भवतु। कर्तृत्वविषये विचारः। इमानि वेदादीनि भूतानि स्वयमेव स्वविकारान् सृजन्ति न वा इति पृष्टं। स्वयमेव स्वविकाराणां सृष्टौ कर्तारो भवन्ति वा इति। तत्र पार्थिवानां सृष्टौ पृथिव्यादीनां कर्तृत्वं, पञ्चमहाभूतानां मध्येपि एकैकस्य स्वस्वविकारसृष्टौ कर्तृत्वम् इति द्वयमपि विवक्षितं। पार्थिवानां पदार्थानां सृष्टौ भूतानां मूलभूतानां भूतानां कर्तृत्वं, वायोः सृष्टौ आकाशस्य कर्तृत्वं, अग्नेः सृष्टौ वायोः कर्तृत्वं, जलस्य सृष्टौ अग्नेः कर्तृत्वम्। एवं रीत्या कर्तृत्वं केवलं भूतानामेव भवतु, परमेश्वरस्य कर्तृत्वं मास्तु। अस्ति वा न वा इति शङ्का। आहोस्वित् परमेश्वर एव तेन तेन आत्मना अवतिष्ठमानः अभिध्यायन् तं तं विकारं सृजति इति। अयमेव सिद्धान्तो वक्तव्यः। परमेश्वर एव तेन तेन पृथिव्यादिरूपेण अवतिष्ठमानः तदवच्छिन्नः इति। किं करोति? अभिध्यानम् अभिध्यायन् संकल्पं कुर्वन् तं तं विकारं सृजति इति सन्देहे सति। एवं सन्देहो भवति वा इदानीम् इति द्रष्टव्यम्। अत्र पूर्वपक्षः उच्यते प्राप्तं तावत् स्वयमेव सृजति इति। कुतः? आकाशाद् वायुः, वायोरग्निः इत्यादि स्वातन्त्र्यश्रवणात्। स्वातन्त्र्यं श्रूयते आकाशाद् वायुः, वायोरग्निः इति। तत्र शङ्का भवति, एतावन्मात्रेण निर्णेतुं शक्यते वा? आकाशाद् वायुः इत्यत्र स्वातन्त्र्यमिति किमर्थम् उक्तं? कर्तृत्वं। कर्तृत्वं वक्तुं स्वातन्त्र्यमित्युक्तं। कर्तृत्वं तत्र न श्रूयते, उपादानत्वं खलु श्रूयते। पञ्चमी बलात् आकाशाद् वायुः, वायोरग्निः इति पञ्चमी बलात् कर्तृत्वं तु न प्रतीयते, उपादानत्वमेव लभ्यते। तर्हि कथम् एतेन निर्णयः इति चेत् सत्यम्। अत्र कर्तृत्वमपि अत्र यद्यपि विभक्तिबलात् न लभ्यते, परन्तु अन्यस्य अश्रवणात्, अन्यस्य कर्तुः तत्र अश्रवणात् यत् श्रुतं तस्यैव कर्तृत्वं वक्तव्यम् इति पूर्वपक्षिणाम् आशयः। तावन्मात्रं न, अग्रे उदाहरिष्यमाणं वाक्यं वर्तते। तत्तेज ऐक्षत ता आप ऐक्षन्त इति च भूतानामपि चेतनत्वश्रवणादिति। मध्ये शङ्का कृता, ननु अचेतनानां स्वतन्त्राणां प्रवृत्ति प्रतिषिद्धा खलु इति। सांख्यखण्डनकाले अचेतनानां स्वतन्त्राणां प्रवृत्तिः प्रतिषिद्धा खलु इत्युक्ते नैष दोषः। तस्य खण्डनाय वाक्यम् आनीतं। तत् तेज ऐक्षत ता आप ऐक्षन्त इति छान्दोग्यवाक्यम् आनीतं। तत्र स्पष्टमेव कर्तृत्वं श्रूयते। तत् तेज ऐक्षत इत्यस्ति, ऐक्षन्त इत्यस्ति। तर्हि चेतनधर्मः श्रूयते इति कृत्वा चेतनत्वम् अत्र अङ्गीकर्तव्यम्। एतेषां भूतानामपि चेतनत्वम् अङ्गीकर्तव्यम्। अङ्गीक्रियमाणे च चेतनत्वे चेतनत्वं नास्ति इति कृत्वा अनेन अपराधेन तेषां कर्तृत्वं न भवति इति वक्तव्यम् इति नास्ति।
एवञ्च पूर्वपक्षी अत्र किं करोति तत्तेज ऐक्षत ता आप ऐक्षन्त इत्यादि वाक्यबलात् भूतानां चेतनत्वञ्च अङ्गीकृत्य चेतनत्वञ्च स्वीकृत्य तेषामेव कर्तृत्वम् उपादानत्वं च कर्तृत्वं च तेषामेव इति एतद् व्यवस्थापयितुम् इच्छति। एवं पूर्वपक्षिणाम् आशयः वर्तते। भूतानामपि चेतनत्वश्रवणादिति। एवञ्च यद्यपि आकाशाद् वायुः इत्यत्र विभक्तिबलात् कर्तृत्वं न प्रतीयते, किन्तु कर्ता अन्यो न श्रूयते इति कृत्वा कल्पनं कर्तव्यं तस्यैव कर्तृत्वमिति। परन्तु तत्तेज ऐक्षता इत्यादि वाक्ये स्पष्टमेव आख्यातप्रत्ययेन कर्ता लक्ष्यते तत्तेज ऐक्षत इति। तेजसः एव ईक्षणक्रिया कर्तृत्वं श्रुतम्, ईक्षणं च सृष्ट्यर्थम् इति कृत्वा सृष्टिं प्रत्यपि तस्यैव कर्तृत्वम् इति स्पष्टं वक्तुं शक्यते। ईक्षणाश्रयः स्पष्टं प्रतीयते। ईक्षणाश्रयाः आपः, ईक्षणाश्रयः तेजः इति खलु वाक्यार्थबोधः। तर्हि कर्तृत्वमिदमेव कर्तृत्वं तत् स्पष्टं ज्ञायते इत्यनेन एतावता पूर्वपक्षः प्रापितः। इदानीम् अस्माकं पुनः एतदुपरि शङ्का भवति, इदं वाक्यं मुख्यार्थे न योजनीयम् इत्यपि निर्णीतं किल ईक्षत्यधिकरणे इति। ईक्षत्यधिकरणे इदं वाक्यं मुख्यार्थे न योजनीयम् इति निर्णीतं खलु। तर्हि कथम् एवं पूर्वपक्षः आपादयितुं शक्यते इति चेत् तत्र वक्तव्यम्, अधिकरणानां रीतिः एवं वर्तते। तत्र वेदान्तशास्त्रे यद्यत् प्रमेयं सर्वं केनचित् अधिकरणेन निर्णेतव्यमेव, किञ्चित् वाक्यमादाय। तदर्थम् अधिकरणानि तत्र तत्र विशीर्णानि भवन्ति। अन्यस्मिन् अधिकरणे सिद्धं विषयं स्वीकृत्य अन्यत्र निर्णयः क्रियते इत्येव। अतः ईक्षत्यधिकरणम् एतस्य निर्णयार्थम् आगतं न, एतस्य अंशस्य निर्णयार्थम् ईक्षत्यधिकरणम् आगतम् इति तु न, किन्तु अन्यार्थमेव साङ्ख्यमतनिराकरणाय। तत्र अचेतनानां तत्र किमस्ति, पृथिव्यादीनां चेतनत्वं नास्ति इति अनेन अधिकरणेन सिद्धं विषयं स्वीकृत्य तत्र साङ्ख्यः निराक्रियते इत्येव। एवञ्च तत्र निर्णीतम् इति न, तदधिकरणम् एतदर्थं न, इदं तु अधिकरणम् एतदर्थमेव। तेषां पृथिव्यादीनां चैतन्यं नास्ति। अन्यथा पूर्वपक्षी तदुपरि पृच्छेत्, यतोहि पृथिव्यादीनां चेष्टा न दृश्यते, तर्हि चैतन्यं नास्ति इति स्पष्टं खलु इत्युक्ते तथा न, अनभिव्यक्तरूपेण चैतन्यम् अस्ति इति। यथा तत्र न विलक्षणत्वादस्य तथात्वञ्च शब्दादित्यत्र पृष्टं केनचित्, सः पूर्वपक्षी स्वकीयं मतम् उपस्थापयेत् अनभिव्यक्तत्वात्। विज्ञानं च अविज्ञानं च इति श्रुतिरपि अभिव्यक्तत्व अनभिव्यक्तत्वाभिप्रायेण भवतु इति सः एतदुपरि पृच्छेत्। एवञ्च तस्य मतस्य जगत् सर्वं चेतनमेव इति कश्चित् यदि वदेत्, अभिव्यक्ति अनभिव्यक्तिभ्यामेव विशेषः जगत् सर्वं चेतनमेव इति कश्चित् वदेत्, तर्हि तस्य मतं खण्डनीयं। तदर्थम् एकम् अधिकरणम् अपेक्षते, तदेव इदमधिकरणम् इति स्वीकर्तव्यम्। अत्र स्वीकृतं निर्णयम् आदाय अन्यत्र पूर्वपक्षिणां निराकरणादिकं क्रियते इत्येव। तस्मात् अस्मिन् अधिकरणे अधिकरणान्तरेण इदं गतार्थम् इति न वक्तव्यं। सः विषयः अत्र अन्यत्र यद्यपि उक्तोपि विषयः अत्र समर्थ्यते इत्येव। एवञ्च पूर्वपक्षिणा उक्तं तत्तेज ऐक्षता इत्यादि श्रुतिबलात् तेज आदीनामपि चैतन्यम् अस्ति, तच्च यदा अपेक्षते तदा अभिव्यक्तं भवति, सर्वदा अनभिव्यक्तम् इति न, प्रायेण अनभिव्यक्तम्। इदानीं तत्र अभिव्यक्तिर्न दृश्यते इति वयं पश्यामः, परन्तु यदा भूतानां सृष्टिः कर्तव्या भवति तदानीम् अभिव्यक्तं भवति, सत्याम् अपेक्षायाम् अभिव्यक्तं भवति। अस्माकमपि तथैव सुषुप्तिकाले चैतन्यम् अनभिव्यक्तं, जाग्रत्काले तत् अभिव्यक्तं वर्तते, कार्यकरणम् अपेक्षते तदानीम् अभिव्यक्तं, नो चेत् अनभिव्यक्तम्। एवं च तेषामपि चैतन्यस्य सत्वात्
सृष्टिकर्तृत्वम् अस्तु इत्येवं प्राप्ते इदम् अभिधीयते। स एव परमेश्वरः तेन तेन आत्मना अवतिष्ठमानः अभिध्यायन् तं तं विकारं सृजति इति वक्तव्यम् इति। अत्र तु इयं शङ्का अवश्यं न कर्तव्या, यतः परमेश्वरः तेन तेन आत्मना अवतिष्ठमानः, तेन तेन आत्मना इत्युक्ते पृथिव्यात्मना, अबात्मना, वायुवात्मना इत्येवम् अवतिष्ठमानः अभिध्यायन् सङ्कल्पं कुर्वन् तं तं विकारं सृजति इत्येव अङ्गीकर्तव्यं। कुतः? तल्लिङ्गात्। तथा हि शास्त्रं यः पृथिव्यां तिष्ठन् यः पृथिव्या अन्तरो यं पृथिवी न वेद यस्य पृथिवी शरीरं यः पृथिवीम् अन्तरो यमयति एषत आत्मा अन्तर्यामी अमृतः इति बृहदारण्यके अन्तर्यामी ब्राह्मणे सर्वत्र परमेश्वर एव अन्तर्यामीरूपेण स्थित्वा नियमनं करोति, पालनं कार्य तेन यद्यत् कार्यं क्रियते तत्र सर्वत्र कर्तृत्वेन चेतनः कश्चन अपेक्षते। स च चेतनः कः इत्यपेक्षायां परमेश्वर एव इति तु स्पष्टम् उक्तम् अन्तर्याम्यधिकरणे। तदत्र आनीय योजयति। इत्येवं जातीयकं साध्यक्षाणामेव भूतानां प्रवृत्तिं दर्शयति। साध्यक्षाणाम्, अध्यक्षो नाम चेतनः, प्रेरकः, कर्ता। साध्यक्षाणामेव भूतानां प्रवृत्तिं दर्शयति, न तु अध्यक्षरहितानां केवलानां। केवलजडस्य प्रवृत्तिर्नेष्यते, केवलं तु तेषां जडत्वमेव, न तु चेतनत्वम् इति। तथा सोकामयत बहुस्यां प्रजायेया इति प्रस्तुत्य सच्चत्यच्चाभवत् तदात्मानं स्वयमकुरुत इति च तस्यैव च सर्वात्मभावं दर्शयति। तस्यैव परमेश्वरस्य सर्वात्मभावः। तदात्मानं स्वयमकुरुत इत्यनेन उपादानत्वं सूच्यते खलु। स्वस्यैव अन्यथाभावं सम्पादितवान्, स्वस्वरूप उपमर्दं विनैव, स्वस्वरूप उपमर्दं विनैव विवर्तकारणं भूत्वा प्रपञ्चाकारेण अवस्थितिं सम्पादितवान् परमात्मा इति स्पष्टं वर्तते। सोकामयत बहुस्याम् इत्यत्र अहमेव बहुस्याम्, अहमेव बहुधा भवेयम् इत्येवं सङ्कल्पस्य आकारः उक्तः। एवं सच्चत्यच्च अभवत् इति उच्यते। सच्चत्यच्च अभवत् कः? सः परमात्मा सच्चत्यच्च अभवत्। एवञ्च स्वयमेव सच्चत्यच्च अभवत् इति कथनेनापि उपादानोपादेय भावः ज्ञायते। एवं तदात्मानं स्वयम् अकुरुत इति स्वस्यैव स्वरूपम् अकुरुत इति कर्मत्वम्। इदमेव आत्मकृतेः परिणामात् इत्यनेन प्रकृत्यधिकरणे इदमेव वाक्यम् उद्धृतम्। आत्मकृतेः, आत्मविषयिणी कृतिः, स्वात्मानमेव अन्यथा प्रदर्शयति इत्येवं रीत्या वाक्यानि वर्तन्ते इति कृत्वा सर्वात्मभावः तस्य वर्तते। तस्मात् चेतनस्यैव परमेश्वरस्य सर्वात्मभावस्य उक्तत्वात् सर्वत्र चेतनसम्बन्धं विना किञ्चित् नास्ति इति ज्ञायते। अस्तु, तर्हि चेतनसम्बन्धमात्रेण सर्वेषां चेतनत्वम् आगतं खलु। इदानीं पृथिव्याः एव कर्तृत्वं भवतु इति न आशङ्कनीयं, यतोहि चेतनसम्बन्धमात्रेण चेतनत्वव्यवहारो न पर्याप्तः। चेतनस्य अहमाकारेण अभिव्यक्तिरपेक्षते। तदस्ति वा? तन्नास्ति। पृथिव्यादीनाम् अन्तःकरणाभावात् चैतन्यस्य अहमित्याकारेण प्रतिफलने तत्र प्रतिफलयितुं सामर्थ्यं नास्ति, प्रतिबिम्बनसामर्थ्यं नास्ति इति कृत्वा अहमिति आविष्कारः नास्ति तत्र। तस्मात् यादृशं चेतनत्वं कर्तृत्वाय अपेक्षते। अहमिति भावयितुं योग्यत्वम्, अहमिति भावनाश्रयत्वं, कल्पना सङ्कल्पाश्रयत्वं तदपेक्षते। तद्विना कर्तृत्वं लोके नैव दृष्टं, नैव उपपादयितुं शक्यते इति कृत्वा सर्वस्यापि जडस्य इयमेव स्थितिः। अहमाकारवृत्तिर्नास्ति, अहमाकारवृत्तिर्नास्ति इति कृत्वा पृथिव्यादीनां यद्यपि चैतन्यसम्बन्धो वर्तते, चैतन्यसम्बन्धमात्रेण तत्र कर्तृत्वस्य कृते अपेक्षितं चैतन्यं। कीदृशं चैतन्यम्? अहमित्याकारेण अभिव्यज्यमानम् अभिव्यक्तियोग्यं चैतन्यं, तत् कल्पयितुं न शक्यते। तस्मात् चैतन्यसम्बन्धमात्रेण चेतनत्वव्यवहारः क्रियते इत्युक्ते क्रियतां, तेन विरोधो नास्ति।
चैतन्यसम्बन्धमात्रेण सर्वं जगत् चेतनम् इति उच्यते वा अथवा प्रकाशमानत्वमात्रेण चेतनम् इत्युच्यते वा आरोपितं प्रकाशमादाय यथा आरोपितं सत्त्वमादाय सदित्युच्यते तद्वद् आरोपितं प्रकाशमादाय चेतनम् इति उच्यते चेत् उच्यतां तेन कोऽपि शास्त्रविरोधो नास्ति परन्तु लोके चेतनम् अचेतनम् इति विभागस्तु एतत् कृतो न अहमाकारवृत्तिमत्वेन तदनुबन्धि अन्ये च रागद्वेषादयः सुखदुःखमोहादयः ये वृत्तिविशेषाः तादृशवृत्तिविशेषविशिष्ट अन्तःकरणप्रतिबिम्बितत्वेन अथवा तादृश अन्तःकरणवत्वेन तादृशप्रतिबिम्बविशिष्ट अन्तःकरणवत्वेन चेतनत्वव्यवहारः तद्भावे अचेतनत्वव्यवहारः इति लोके अस्ति तत्र अन्तःकरणवत्वम् इति नियमो मास्तु यतः अन्तःकरणवत्वमेव अपेक्षते इत्युच्यमाने परमात्मनः अपि इदानीं सृष्ट्यर्थं कर्तृत्वम् अपेक्षितं निरूपयितुं न शक्येत अतः अहमाकारवृत्तिमत्वम् इति वक्तव्यम् अहमित्याकारेण उल्लिखितुं योग्यं यत् ज्ञानं तादृशज्ञानवत्वम् इति वक्तव्यम् अहम् इत्याकारेण उल्लेखयोग्यस्य ज्ञानस्य आश्रयः यः भवति सः कर्ता भवति इत्येव व्याप्तिः लोके गृहीता सा च व्याप्तिः परमात्मनि न भञ्जनीया अत एव श्रुतिः अहं बहु स्याम् इत्येव अहम् इति परमात्मनि प्रयोगं दर्शयति ईक्षणादिकञ्च दर्शयति श्रुतिः तच्च मायावृत्तिमादाय अस्माभिः उपपादयितुं शक्यते एतदर्थम् अन्तःकरणस्य अपेक्षा इति नियमो नास्ति परमात्मनश्चेत् अन्तःकरणापेक्षा नास्ति तत्स्थानिका माया वर्तते इति कृत्वा तदादाय उपपादयितुं शक्यते एवञ्च तादृशस्य परमात्मनः सर्वात्मभावो वर्तते इति कृत्वा तदसम्बद्धः कोऽपि पदार्थो नास्ति इति कृत्वा जडस्य कर्तृत्वं वक्तव्यं बलात् कल्पनीयम् इति तु नास्ति अतः परमात्मन एव कर्तृत्वम् अस्तु इति समर्थितं तदात्मानं स्वयम् अकुरुता इति च तस्यैव सर्वात्मभावं दर्शयति यत्तु ईक्षणश्रवणम् अप्तेजसोः तत् परमेश्वर आवेशवशादेव द्रष्टव्यम् इति परमेश्वर आवेशवशात् परमेश्वरावच्छिन्नत्वात् ईक्षणं श्रुत्या प्रदर्श्यते न तु स्वकीयं तत् यथा सत्वं परमेश्वरावेशादेव वक्तव्यम् आरोपबलात् तद्वदेव इदमपि आरोपं कृत्वा श्रुतिर्व्यवहरति तावदेव तत्तु मुख्यं न इति नान्योतोऽस्ति द्रष्टा इति ईक्षित्रन्तरप्रतिषेधाच्च इदमपि अन्तर्यामी ब्राह्मणे अन्तर्यामिणम् उक्त्वा अस्तु अन्तर्यामी अस्ति अन्योपि कश्चन द्रष्टा वर्तताम् इति पृष्टे न इति श्रुतिविरोधो वर्तते नान्योतोऽस्ति द्रष्टा अन्तर्यामी एकः द्रष्टा अन्योपि द्रष्टा अस्तु जीवरूपो वा जडरूपो वा पृथिव्यादिरूपो वा जीवरूपो वा अस्तु इत्युक्ते नास्ति इति स्पष्टमेव उक्तं नान्योतोऽस्ति द्रष्टा अतः अन्यः द्रष्टा नास्ति इति उक्तं प्रकृतत्वाच्च सतः ईक्षितुः तदैक्षत बहुस्यां प्रजायेय इत्यत्र सतः ईक्षितुः प्रकृतत्वाच्च इति अन्वयः अत्र ईक्षिता कः प्रकृतः ईक्षिता परमात्मा एव सत्पदार्थः अत्र प्रकृतो वर्तते छान्दोग्ये सत्पदार्थः तस्यैव ईक्षणम् आदौ उक्तम् अनन्तरं तदीयमेव ईक्षणम् अप्तेजसोः आरोप्य तत्तेज ऐक्षत ता आप ऐक्षन्त इत्युक्तं श्रुत्या तावदेव एवञ्च तत्तेज ऐक्षता इति श्रवणमात्रेण तत्र तेज आदीनाम् अभिव्यक्तचेतनत्वं वर्तते इति न कल्पनीयम् अनभिव्यक्तचेतनत्वं वर्तते इत्यपि चैतन्यवत्वं वर्तते इत्यपि न कल्पनीयम् चैतन्यसम्बन्धेन चेतनत्वव्यवहारस्तु गौणः उपपादनीयः इति एतेन अधिकरणेन इदानीम् अयं विषयः निर्णीतः अस्य निर्णीतस्य विषयस्य अन्यत्र बहुत्र उपयोगं कुर्वन्ति तावदेव एतावता भूतानां सृष्टिः निरूपिता
तत्र उपादानत्वं कस्य निमित्तत्वं कस्य इति च निर्णीतं। निमित्तत्वं नाम कर्तृत्वरूपं निमित्तत्वं परमात्मनः एव, कर्तृत्वरूपं निमित्तत्वं परमात्मनः एव। परमात्मनः एव इत्युक्ते किं? तेजोवच्छिन्नस्य परमात्मनः इति वक्तुं शक्यते। उपादानत्वमपि तथैव, तेजोवच्छिन्नस्य परमात्मनः अथवा अभवच्छिन्नस्य परमात्मनः इत्येव। परिणामिकारणत्वं तु जडस्य वक्तुं शक्यते इति तु विशेषः। यतः उपादानत्वं द्वेधा, उपादानत्वं विवर्तोपादानत्वं परिणाम्योपादानत्वम् इति द्वेधा वक्तव्यं। तत्र विवर्तोपादानं कः इति पृष्टे सर्वत्र परमात्मा एव, सर्वत्र। तत्र किञ्चित् विशेषणं दातुं शक्यते। तेजोवच्छिन्नपरमात्मा, पृथिव्यवच्छिन्नपरमात्मा, अभवच्छिन्नपरमात्मा, आकाशावच्छिन्नपरमात्मा इति तथा तावदेव। परन्तु विवर्तकारणत्वं विवर्तोपादानत्वं तु तस्यैव इति एकः निर्णयः जातः। अन्यः निर्णयः कर्तृत्वमपि तस्यैव इति, कर्तृत्वमपि तस्यैव। तर्हि पृथिव्यादीनां किम् अस्ति इत्युक्ते परिणाम्योपादानत्वं वक्तुं शक्यते। परिणाम्योपादानत्वं तु मूलं परिणाम्योपादानं, मूलभूतं परिणाम्योपादानं माया। अन्यानि अवान्तरपरिणाम्योपादानानि माया अवच्छिन्न आकाशः, मायावच्छिन्न माया आकाश एतदुभयावच्छिन्नः वायुः, माया आकाश वायु एतत् तृतयावच्छिन्नं तेजः, एवं वक्तव्यं भवति। उपादानम् इति एवम् उपादानविषयेपि निर्णयः भवति। एवं भूतानाम् उत्पत्तिरस्ति, पञ्चानामपि भूतानाम् उत्पत्तिप्रतिपादकश्रुतिः परीक्षिता। एवं प्राप्ते इतः परं प्रलयो निरूप्यते, विपर्ययाधिकरणम् इति। विपर्ययेण तु क्रमो अत उपपद्यते च। इदं वाक्यं सूत्रं परिभाषायामपि उद्धृतमस्ति। प्रलयस्य क्रमस्तु विपर्ययेण भवति, सृष्टिक्रमविपर्ययेण प्रलयस्य क्रमः इति निर्णयार्थम् इदम् अधिकरणम्। भूतानाम् उत्पत्तिक्रमश्चिन्तितः, अथ इदानीम् अप्ययक्रमश्चिन्त्यते। अप्ययो नाम प्रलयः, अप्ययक्रमः प्रलयस्य क्रमश्चिन्त्यते। किम्? अनियतेन क्रमेण अप्ययः उत उत्पत्तिक्रमेण अथवा तद्विपरीतेन इति त्रेधा संशयः। अनियतेन क्रमेण अप्ययः इत्युक्ते कश्चिदपि क्रमो नास्ति, क्रम एव मास्तु, यथा कथञ्चित् येन केनापि क्रमेण इति वक्तव्यं वा, अथवा उत्पत्तिक्रमेणैव इति वक्तव्यं वा, अथवा उत्पत्तिक्रमविपरीतक्रमेण इति वक्तव्यं वा इति। तत्र विपरीतक्रमेण इति निर्णयः। तत्र आदौ पूर्वपक्षः अनियतेन येन केनापि क्रमेण इति। त्रयोऽपि च उत्पत्तिस्थितिप्रलयाः भूतानां ब्रह्मायत्ताः श्रूयन्ते, यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति इति। ब्रह्माधीनाः उत्पत्तिस्थितिप्रलयाः श्रूयन्ते। तर्हि अत्र इदं किमर्थम् उक्तम् इत्युक्ते क्रमश्चिन्तनीयः इति। उत्पत्तिक्रमे निरूपिते तत्प्रसङ्गात् प्रलयक्रमो निरूप्यते इति वक्तव्यं खलु। तर्हि एतत् प्रथमतः श्रुतौ श्रूयते इति वक्तव्यं, तदर्थम् उक्तं तावदेव। उत्पत्त्यनन्तरं स्थितिः, अनन्तरं प्रलयश्च श्रुत्या उच्यते। तर्हि क्रमः कः इति इदानीं जिज्ञासायां सत्याम् अत्र आदौ अनियमः अविशेषादिति प्राप्तम् इति। आद्यपूर्वपक्षः अनियम एव, कोऽपि नियमो नास्ति येन केनापि क्रमेण इति। अविशेषात् इत्युक्ते विशेषावधारणे कारणं नास्ति, अनेनैव क्रमेण इत्यत्र अवधारणं कर्तुं किमपि प्रमाणं नास्ति। तर्हि अविशेषात् अनियमः इत्येव भवतु इति कश्चन पूर्वपक्षः। तत्र अनियमेन इति भवति वा इति शङ्कायां भवति इति उच्यते। किमपि नियामकं नास्ति इति कथं भवता उच्यते इति चेत् नियामकं किं वक्तव्यं भवता? यदि वा लोकानुभवः नियामको वक्तव्यः अथवा श्रुतिर्वक्तव्या, श्रुतिश्च नोपलभ्यते। सृष्टिं क्रमेण श्रावयति श्रुतिः,
प्रलयं तु प्रलयक्रमं नैव प्रतिपादयति कापि श्रुतिः। अथवा यत्र इदानीं छान्दोग्यमेव स्वीक्रियताम् अथवा तैत्तिरीयकं स्वीक्रियतां तत्र सृष्टिः श्राविता, सम्यक् श्राविता सृष्टिः, क्रमेण सृष्टिः श्राविता। प्रलयविषये किमपि नोक्तं, प्रलयो भवति इत्येव उक्तं, प्रलयो न भवति इति न, भवति इत्युक्तं, परन्तु केन क्रमेण इति वक्तव्यमासीत्। सत्यां विवक्षायां तद् वक्तव्यमासीत्, नैव उच्यते इति कृत्वा अविशेषात् इति। तत्र विशेषो नास्ति इत्येव। यदि विशेषः कश्चन स्यात् तर्हि अत्यन्तं जागरूका श्रुतिः सृष्टिं यथा क्रमेण श्रावयति तथा प्रलयं किमर्थं न श्रावयति, तस्मात् न श्रावयति इति कृत्वा श्रुतेः तत्र विवक्षा नास्ति इति ज्ञायते। तर्हि क्रमनियमो नापेक्ष्यते इति लभ्यते। अस्तु, तर्हि लोक अनुभवम् अनुसृत्य कश्चन नियमः कल्पयितुं शक्यते वा? प्रलयस्य कश्चन क्रमो वर्तते इत्यत्र लोकानुभवं पुरस्कृत्य कश्चित् क्रमः कल्पयितुं शक्यते वा इत्युक्ते न शक्यते इति। यतोहि लोकेपि नियमो न दृश्यते। कदाचित् कार्यं कारणे विलयं गच्छति, अनन्तरं कारणं नश्यति इत्युक्ते प्रथमतः कार्यं नश्यति अनन्तरं कारणं नश्यति इति क्वचित् दृश्यते। यथा घटनाशस्थले घटरूपं कार्यं कम्बुग्रीवादिस्वरूपं प्रथमं नश्यति, अनन्तरं कपालमाला तिष्ठति, अनन्तरं कपालमाला अपि चूर्णीक्रियते, एवं भवति। तर्हि प्रथमं कार्यं नश्यति, अनन्तरं कारणम्, एतत् प्रथमतः निर्णेतव्यं सर्वत्र तथैव इति। तदानीमेव कार्यस्य कारणे लयः, अनन्तरं कारणस्य तत्कारणे लयः इत्यादि कारण उत्पत्तिक्रमविपरीतक्रमेण क्रमः अत्र अपेक्षते इति वक्तव्यं चेत् लोके तथा व्यवस्था अपेक्षते, लोके तथा व्यवस्था दृश्यते इति वक्तव्यं। तत् न वक्तुं शक्यते, यतोहि यद्यपि क्वचित् दृश्यते तथापि अन्यत्र अन्यथापि दृश्यते। इदानीं घटस्थले तथा दृश्यते इति वदामः। प्रथमतः कार्यं नश्यति, अनन्तरं कारणम् इति, एवं क्रमेणैव नाशः इति। परन्तु कुत्रचित् यदा अग्निसंयोगेन पटो दह्यते, अग्निसंयोगेन यत्र पटो दह्यते तत्र किं भवति, प्रथमतः पटः दह्यते अनन्तरं तन्तुर्दह्यते इति नास्ति, युगपदेव तन्तोः पटस्य च दाहः इत्यपि दृश्यते। एवञ्च कार्यकारणयोरुभयोरपि साक्षात् नाशकसंयोगः यदा भवति, नाशकसम्बन्धो यदि भवति, यत्र भवति तत्र युगपदेव नाशः लोके। कार्यकारणयोः उभयोरपि नाशकपदार्थेन सम्बन्धः यदि युगपद् भवति तत्र युगपदेव नाशः इत्यपि वक्तुं शक्यते। तद् घटस्थलेपि तथैव। घटः कपाली प्रथमतः विनश्यति, कपालरूपेण तिष्ठति, अनन्तरमेव चूर्णीभवति इति कोऽपि नियमो नास्ति। कदाचित् साक्षादेव चूर्णीकुर्यात् कश्चित् घटं, साक्षादेव घटं कश्चित् चूर्णीकरोति इति मन्यतां, तत्र किं जातं, क्रमो न दृश्यते, एवं क्रमः कल्पयितुं न शक्यते। एवञ्च लोकानुभवं दृष्ट्वापि अत्र कोऽपि क्रमः कल्पयितुं न शक्यते इति कृत्वा कल्पकाभावात् क्रमो मास्तु, येन केनापि क्रमेण यथा यत्र यथा दृष्टं तथा इति खलु लोके। तदापि कदाचित् एवं क्रमेण स्यात्, कदाचित् अन्येन क्रमेण स्यात्, यथा कथञ्चित् स्यात्, कदाचित् युगपद्वा स्यात्। पञ्चमहाभूतानां युगपत् प्रलयः इत्येव अस्तु, अथवा क्रमेण वा येन केनापि क्रमेण वा अस्तु इति। तत्र क्रमनिर्णयो नावश्यकः इति एकः पूर्वपक्षः। अथवा इति अग्रे, अथवा इत्यनेन किमुच्यते, यदि किञ्चित् नियामकं यदि लभ्यते तर्हि तत् कल्पयितुम् उचितम् इति। यतोहि प्रलयस्य क्रमो दृष्टः, प्रलयस्य क्रमो यदा दृश्यते, श्रुतिर्यद्यपि न प्रलयस्य न, सृष्टेः क्रमो यदा दृश्यते, श्रुतिः स्पष्टं श्रावयति, प्रलयस्य क्रमं न श्रावयति इत्येतावन्मात्रेण प्रलयस्य क्रमो नास्ति इत्येव श्रुतेर्विवक्षा इति न वक्तव्यं। यतोहि स्वयमेव ऊहनीयं, श्रुतिस्तु सर्वं न वदति, सर्वं न उपदिशति।
प्रकृतियागस्य अङ्गानि उपदिशति, विकृतियागस्य अङ्गानि न उपदिशति, तर्हि किं कर्तव्यं? प्रकृतौ यानि अङ्गानि तानि अतिदेष्टव्यानि इति खलु इत्यपि दृश्यते श्रुतेः रीतिः। तस्मात् श्रुतिः सर्वं वदति इति न, यत् स्वयमेव अतिदेशेन वा कल्पनया वा अन्यथा अनुपपत्या वा अर्थापत्यादिद्वारा वा अस्माभिरवगन्तुं शक्यते, तत्तु श्रुतिर्न वदति, साक्षात् न वदति। तर्हि किं कर्तव्यम्? अत्र प्रलयस्य क्रमो नोक्तः श्रुत्या इत्येतावन्मात्रेण प्रलयस्य क्रमो नास्ति, श्रुतेरविवक्षितं तत् इति न वक्तव्यं। तर्हि किं कर्तव्यम् इत्युक्ते सृष्टेः यः क्रमः, उत्पत्तेः यः क्रमः, सः क्रमः प्रलयस्यापि अतिदिश्यताम् इति। इदमेव अथवा इत्यनेन पूर्वपक्षः क्रियते। उत्पत्तेः क्रमस्य श्रुतत्वात् प्रलयस्यापि क्रमाकाङ्क्षिणः स एव क्रमः स्यात् इत्येवं प्राप्तम् इति। प्रलयस्यापि कः क्रमः इत्याकाङ्क्षा तु स्वयमेव जायते, यतः सृष्टेः क्रमः श्रूयते इति कृत्वा, सृष्टेः क्रमः श्रूयते इति कृत्वा प्रलयस्यापि कश्चित् क्रमः स्यात् इत्येव सम्भाव्यते, किमपि नास्ति इति न। तदानीम् उपस्थितं किमस्ति? उपस्थितत्वात् तत्र उपस्थितिप्रमाणम् आदाय प्रलयस्य क्रमः उपस्थितः, स एव क्रमः न सृष्टेः क्रमः उपस्थितः, स एव क्रमः प्रलयस्यापि आरोप्यतां कल्प्यताम् इति द्वितीयः पूर्वपक्षः। उत्पत्तेः क्रमस्य श्रुतत्वात् प्रलयस्यापि क्रमाकाङ्क्षिणः स एव क्रमः स्यात् इत्येवं प्राप्तम्। एवं पूर्वपक्षे प्राप्ते सिद्धान्तः ततो ब्रूमः विपर्ययेण तु क्रमः अतः उपपद्यते च इति। विपर्ययेण तु प्रलयस्य क्रमः, प्रलयक्रमः अतः, अतः इत्युक्ते उत्पत्तिक्रमात्, अतः विपर्ययेण इत्यन्वयः। उत्पत्तिक्रमात् विपर्ययेणैव प्रलयस्य क्रमो वक्तव्यः। उत्पत्तिक्रमात् विपर्ययेणैव प्रलयस्य क्रमः भवितुमर्हति। अतः विपर्ययेण तु क्रमः, तु शब्दः पूर्वपक्षव्यावृत्त्यर्थः इति। कुतः उपपद्यते च इति अंश इदम् उपपत्तिश्च प्रदर्श्यते। तथा हि लोके दृश्यते, येन क्रमेण सोपानमारूढः ततो विपरीतेन क्रमेण अवरोहति इति सोपानारोहणन्यायः। यद्यपि प्रलयविषये कोऽपि नियमो न दृश्यते लोके, सत्यं भवदुक्तरीत्या कदाचित् युगपदेव कार्यकारणयोर्नाशो भवति, कदाचित् क्रमेण भवति, सर्वं लोके भवति। परन्तु सोपानारोहणन्यायः इति कश्चन न्यायः अयं लोके दृश्यते। येन क्रमेण सोपानम् आरूढः ततो विपरीतेन क्रमेण अवरोहति इति। परन्तु अनेन कः उपयोगः इति कश्चित् पृच्छेत्। सोपानारोहणस्थले दृष्टः यः न्यायः सः अत्र वक्तव्यः इत्यस्ति वा? यतोहि इदं न सोपानारोहणं, सृष्टिर्नाम सोपानारोहणं न। इदं किम् आलङ्कारिकवत् अत्र किञ्चित् काव्यकल्पनावत् कल्पनेन प्रयोजनमस्ति वा? सोपानारोहणस्थले तथा दृष्टं सम्यक्, तस्य च अस्य च कः सम्बन्धः इति कश्चित् पृच्छेत्। किञ्चित् साजात्यं वर्तते तावदेव। सृष्टिर्नाम सोपानारोहणं न। तर्हि सोपानारोहणस्थले तथा दृष्टमिति कृत्वा अत्रापि तथा कल्पयितव्यमिति अस्ति वा? नास्ति किल इत्युक्ते सत्यमेव। सोपानारोहणन्यायः इति कश्चन न्यायो वर्तते, सोऽपि अत्र अनुगुणः इति सूचयितुं तदुक्तं। तावन्मात्रेण निर्णयः कर्तुं शक्यते इति न, एतावता निर्णयो न भवति। अतः उच्यते अपि च दृश्यते मृदो जातं घटशरावादि अप्ययकाले मृद्भावम् अप्येति, अभ्यश्च जातं हिमकरकादि अभावम् अप्येति इति। तत्र अस्ति लोके प्रथमतः कार्यनाशः, कार्यस्य कारणे स्थितिः, अनन्तरं कारणस्य तत्कारणे स्थितिः इत्येवं रूपेण दृश्यते, बहुत्र दृश्यते। मृदो जातं घटशरावादि अप्ययकाले मृद्भावम् अप्येति। मृदः जातं घटशरावादि मृद्रूपं प्राप्नोति इति दृश्यते। अत्र कोऽपि व्यभिचारः भवता प्रदर्शयितुं न शक्यते। तत्र कपालादीनां कपालादिभावं प्राप्यैव मृद्भावं प्राप्नोति
इति नियमो नास्ति इत्येव भवता वक्तव्यं। सत्यम्। अनेन किं ज्ञातव्यं, कपालस्य मध्ये तत्र उपादानत्वं मास्तु इत्येव। उपादानं मृदेव, कपालस्य उपादानत्वं वक्तव्यमेव इति कोऽपि आग्रहः अस्माकं नास्ति, वैशेषिकाणामेव सः आग्रहः। तर्हि पूर्वोक्तरीत्या यदा युगपत्कार्यकारणयोः नाशकसम्बन्धो भवति तदानीं युगपन्नाशः वक्तव्यः एव, अन्यागतिर्नास्ति। यथा पटदाहस्थले, परन्तु यदा तु युगपत्नाशकसम्बन्धो नास्ति अथवा युगपत्नाशकसम्बन्धो वर्तते इत्यत्र प्रमाणं नास्ति, तदानीं क्रमेण इत्येव वक्तुं युक्तं। महाभूतानां लयस्तु यदा जायते तदानीं युगपत् तेषां नाशकपदार्थः युगपत्सम्बद्धो भवति इति तु नास्ति। पटदाहस्थले तथा दृष्टम् इति कृत्वा तथा कल्प्यतां, तथा अङ्गीक्रियतां। परन्तु युगपत्नाशकसम्बन्धः, नाशकपदार्थसमवधानं कार्यकारणयोः युगपद्भवति इति यत्र प्रमाणं नास्ति तत्र तु कर्म एव वक्तव्यः। लोके बहुत्र दृश्यते च, मृदो जातं घटशरावादि, अप्ययकाले मृद्भावम् अप्येति, अद्भ्यश्च जातं हिमकरकादि अभावम् अप्येति, एवं लोके दृश्यते। अतश्च उपपद्यते एतत् लोके दृष्टत्वादिति। यत् पृथिवी अद्भ्यो जाता सति स्थितिकालव्यतिक्रान्तौ अपो अपीयात्, आपश्च तेजसो जाताः सत्यः तेजः अपीयुः गच्छेयुः विलयं प्राप्नुयुः। एवं क्रमेण सूक्ष्मं सूक्ष्मतरञ्च अनन्तरं कारणम् अपीत्य सर्वं कार्यजातं परमकारणं परमसूक्ष्मञ्च ब्रह्म अप्येति इति वेदितव्यम् इति। कार्यं कारणे विलयं गच्छति इत्येवं क्रमः कल्पनीयः। न हि स्वकारणव्यतिक्रमेण कारणकारणे कार्याप्ययो न्याय्यः इति, एतद् उचितं न भवति। स्वकारणम् अतिरिच्य स्वकारणे अप्ययम् अप्राप्य कारणकारणं प्रति अप्ययं प्राप्नोति इति तु न सम्भवति। वस्तुगत्या एतत् सर्वं कल्पनमेव, लोके बहुधा दृश्यते इति पूर्वमेव उक्तम्। अतः किञ्चित् वाक्यमेव अपेक्षते इति कृत्वा एतस्मिन् विषये यद्यपि श्रुतिर्नास्ति तथापि स्मृतिरस्ति इति उच्यते। एवञ्च श्रुतिस्तु यद्यपि प्रलयस्य क्रमं नैव दर्शयति, तावता किं स्मृतौ वर्तते। स्मृतिश्च स्वमूलभूतां श्रुतिं कल्पयिष्यति। एवञ्च श्रुतिर्नोपलभ्यते इत्येव वक्तव्यं, नास्ति इति न वक्तुं शक्यते। छान्दोग्यादिषु नोक्तं तावदेव, अन्यत्र स्यात्। तर्हि स्मृतिबलादपि इदं निर्णेतव्यम् इत्येतदर्थं स्मृतिवाक्यम् उदाह्रियते। स्मृतावपि उत्पत्तिक्रमविपर्येण इव अप्ययक्रमः तत्र तत्र दर्शितः इति। विपर्ययक्रमेणैव दर्शितं। जगत्प्रतिष्ठा देवर्षे, पृथिवी अप्सु प्रलीयते, ज्योतिष्यापः प्रलीयन्ते, ज्योतिर्वायौ प्रलीयते इत्यादि महाभारतं वाक्यं। जगत्प्रतिष्ठा देवर्षे, हे देवर्षे जगत्प्रतिष्ठा, जगत्प्रतिष्ठा इति पृथिव्याः विशेषणं। जगत्प्रतिष्ठा पृथिवी, जगतः प्रतिष्ठा पृथिवी, सा किं भवति? अप्सु प्रलीयते। अनन्तरम् आपः कुत्र प्रलीयन्ते? ज्योतिष्यापः प्रलीयन्ते, आपः ज्योतिषि प्रलीयन्ते, ज्योतिर्वायौ प्रलीयते इत्यादि वाक्यं वर्तते। इत्येवम् आदौ उत्पत्तिक्रमस्तु उत्पत्तावयव श्रुतत्वात् न अप्यये भवितुमर्हति। पूर्वपक्षिणा पृष्टमासीत्, उत्पत्तौ यः क्रमः दृष्टः स एव क्रमः प्रलयस्यापि कृते क्रमाकाङ्क्षायां सत्याम् अतिदिश्यताम् इति पृष्टम्। एवम् अतिदेशो न भवति इति। कुतः? आकाङ्क्षा वर्तते खलु, तर्हि कुतः अतिदेशो न भवति इति चेत् उत्पत्तिक्रमस्तु उत्पत्तावेव श्रुतः, सः उत्पत्तेः क्रमः इत्येव ज्ञायते। अतिदेशेन अन्यत्र प्राप्तिश्च अयोग्यत्वे सति न भवति, न चासौ अयोग्यत्वात् अप्ययेन आकाङ्क्ष्यते इति। अत्र यत्र योग्यता नास्ति तत्र अतिदेशो न भवति।
योग्यताम् अपेक्ष्य खलु अतिदेशः, अतः योग्यता एव नास्ति इति। कुतः योग्यता नास्ति इति, न हि कार्ये ध्रियमाणे कारणस्याप्ययो युक्तः इति। यदि सृष्टिक्रमेणैव प्रलयः स्यात् तर्हि कार्यं कारणं विना निराश्रयं तिष्ठति इति कल्पयितव्यं स्यात्। अयम् अपरः क्लेशः। अतः कार्यं नश्यति प्रथमतः, अनन्तरं कारणं नश्यति इति वक्तुं युक्तम्। यदि द्वयोरपि युगपन्नाशः तर्हि क्लेशो नास्ति। पटदाः स्थले क्लेशो नास्ति, युगपदेव नाशः इति कृत्वा। परन्तु युगपन्नाशः यत्र दृष्टः तत्र स्वीक्रियतां। लोके क्वचित् दृष्टः सम्यक् तत्र स्वीक्रियतां, यत्र न दृष्टः तत्र तन्न कल्पनीयं। किमर्थम् इत्युक्ते यदि महाभूतानां विषये लोके इदानीं सूक्ष्माणि यानि भूतानि तेषां प्रलयस्तु केन क्रमेण, युगपद्वा अथवा अन्येन क्रमेण वा इति पृष्टे युगपदेव इति निर्णयं कर्तुं किमपि कारणं नास्ति। यदि युगपदेव निर्णयः कर्तव्यश्चेत् न तु इदं प्रत्यक्षसिद्धं, तर्हि युक्त्या कल्पनीयम्। एवञ्च कल्पनागौरवं भवति। कुतः कल्पनागौरवम् इति चेत् यदि युगपत्प्रलयः इति वक्तव्यं तर्हि युगपत्प्रलयाय युगपन्नाशनाय नाशकसामग्री काचन युगपदेव प्रवर्तते इति कल्पनीयं। श्रुत्या च नोक्तं, तर्हि अस्माभिरेव कल्पनीयम् इति कल्पनागौरवं भवति। अतः तदपेक्षया तथा कल्पनं न क्रियतां, किन्तु सृष्टिक्रमविपरीतक्रमेणैव एवं बहुत्र लोके दृश्यते। सृष्टिक्रमविपरीतक्रमेण लयः दृश्यते, उपपत्तिश्च भवति। यतोहि अन्यथा कार्यस्य कारणं विना निराश्रयस्थितिः वक्तव्या भविष्यति, तच्च अत्यन्तम् अनुपपन्नं। तस्मात् युगपन्नाशे वक्तव्ये कल्पनागौरवं, नाशकसमवधानं वक्तव्यम् इत्येतत् कल्पनागौरवं। सृष्टिक्रमेणैव क्रमे कल्प्यमाने अयोग्यता कल्पयितुं न शक्यते। कार्यस्य निराश्रयस्थितिर्वक्तव्या आपतेत् इति कृत्वा अयोग्यता अस्ति। तस्मात् किं कर्तव्यं, विपर्ययेणैव कल्पनीयम् इति स्मृतिश्च अनुकूला वर्तते। स्मृत्यनुसारेण स्मृतिश्च विपरीतक्रममेव दर्शयति प्रलयस्य इति कृत्वा तथैव कल्पनीयम् इति। कारणाप्यये कार्यस्य अवस्थानानुपपत्तेः, कार्याप्यये तु कारणस्य अवस्थानं युक्तं, तत्र क्लेशो नास्ति। कार्यं नष्टं परन्तु कारणं तिष्ठति इति कथने क्लेशो नास्ति। लोके बहुत्र तथा दृश्यते, मृदादिषु एवं दृष्टत्वात् इति। अस्तु, ओम्।